शङ्करसम्भवः योगीश्वरो महासेनः कार्तिकेयाग्निनन्दनः स्कन्दः कुमारसेनानीः स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारी रुमापुत्रः क्रौञ्चारिश्च षडाननः वन्दे वल्लीशं वन्दे वल्लीशं वन्दे वल्लीशं वन्दे वल्लीशम् शब्दब्रह्मसमुत्कश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शब्दब्रह्मसमुत्कश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मा गणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थ प्रदर्शनः वन्दे कार्तिकेयं वन्दे कार्तिकेयं वन्दे कार्तिकेयं वन्दे कार्तिकेयम् अष्टविंशतिनामानि मदीयानि हयः पठेत् प्रत्यूषं श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् अष्टविंशतिनामानि मदीयानि हयः पठेत् प्रत्यूषं श्रद्धया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनम् महाप्रज्ञामवाप्नोति नात्र कार्यविचारणा वन्दे सुब्रह्मण्यं वन्दे सुब्रह्मण्यम् इति श्रीरुद्रयामले प्रज्ञाविवर्धनाख्यम् श्रीमत्कार्तिकेयस्तोत्रं सम्पूर्णम् नारायणाय नमो नमः वासुदेवाय नमो नमः नारायणाय नमो नमः वासुदेवाय नमो नमः साक्षात्कరించిన
సత్యస్వరూపుడా అన్నిటాంతటా నువ్వే నిండగా గరిమలగిమలుగా నువ్వే కనులెదుట మహిమగా నువ్వే జన్మ సాఫల్య